ॐ गुरुभ्यो नमः श्रीमद्भगवद्गीता पदमूडव अध्यायं क्षेत्रक्षेत्रज्ञविभागयोगम् पद्नाल्कवश्लोकम् सर्वतः पाणिपादं तत्सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति సర్వత్రా ఆయన చేతులు పాదములు నేత్రములు శిరస్సులు మరియు ముఖములు ఉన్నాయి ఆయన చెవులు కూడా అన్ని ప్రదేశాలలో ఉన్నాయి ఎందుకంటే ఆయన ఈ జగత్తు అంతా వ్యాపించి ఉన్నారు సర్వత సర్వత తత్ తత్ सर्वतः पाणिपादं तत् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् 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 सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः सर्वतः श्रुतिमल्लोके श्रुतिमल्लोके सर्वतश्रुतिमल्लोके सर्वतश्रुतिमल्लोके सर्वमावृत्य सर्वमावृत्य तिष्ठति तिष्ठति सर्वमावृत्य तिष्ठति सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः सर्वतः पाणिपादम् पाणिपादं तत् तत् सर्वतः पाणिपादं तत् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतोक्षिशिरोमुखम् तत, तत, सर्वतोक्षिशिरोमुखम् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं तत् सर्वतोऽक्षिशिरोमुखम् सर्वतः पाणिपादम् तत्सर्वतोक्षिशिरोमुखम् सर्वतः सर्वतः श्रुतिमल्लोके श्रुतिमल्लोके सर्वतश्रुतिमल्लोके सर्वतः श्रुतिमल्लोके सर्वमावृत्य सर्वमावृत्य तिष्ठति तिष्ठति सर्वमावृत्य तिष्ठति सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतोक्षिषिरोमुखम् सर्वतश्रुतिमल्लोके सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वमावृत्य तिष्ठति सर्वतः पाणिपादम् तत् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वमावृत्य तिष्ठति सर्वतःपानिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतःपाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति तःपानिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पानिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतःपानिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखम् सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः सर्वतःपाणिपादं तत्सर्वतोक्षिशिरोमुखं सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वतःपाणिपादं तत् सर्वतोक्षिशिरोलोके सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतश्रुतिमल्लोके सर्वमावृत्य तिष्ठति

सर्वतः पाणिपादम् तत् सर्वतोक्षिशिरोमुखम् सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वम् श्रीकृष्णार्पणमस्तु